अथ एकत्रिंशत् सर्गः। एवं श्रुत्वा स संवादं लक्ष्मणः पूर्वमागतः बाष्पपर्याकुलमुखः शोकं सोढुमशक्नुवन् स भ्रातुश्चरणौ गाढं निपीड्य रघुनन्दनः सीतामुवाचाति यशां राघवं च महाव्रतम् यदि गन्तुं कृता बुद्धिर्वनं मृगगजायुतम् अहं त्वानुगमिष्यामि वनमग्रे धनुर्धरः माया समेतोऽरण्यानि रम्याणि विचरिष्यसि पक्षिभिर्मृगयूथैश्च सङ्घुष्टानि समन्ततः न देवलोकाक्रमणं नाम रत्वमहं वृणे ऐश्वर्यं चापि लोकानां कामयेन त्वया विनाम् एवं ब्रुवाणः सौमित्रिर्वनवासाय निश्चितः रामेण बहुभिः सान्त्वैर्निषिद्धः पुनरब्रवीत् अनुज्ञातस्तु भवता पूर्वमेव यदस्म्यहम् किमिदानीं पुनरपि क्रियते मे निवारणम् यदर्थं प्रतिषेधो मे क्रियते गन्तुमिच्छतां एतदिच्छामि विज्ञातुं संशयो हि ममानघ ततोऽब्रवीन्महातेजा रामो लक्ष्मणमग्रतः स्थितं प्राग्गामिनं धीरं याचमानं कृताञ्जलिं स्निग्धो धर्मरतो धीरः सन्ततं सत्पथे स्थितः प्रियः प्राणसमो वश्यो विजेयश्च सखा च मे मयाद्य सह सौमित्रे त्वयि गच्छति तद्वनं को भजिष्यति कौसल्यां सुमित्रां वा यशस्विनीम् अभिवर्षति कामैर्यः पर्जन्यः पृथिवीमिव सकामपाशपर्यस्तो महातेजा महीपतिः सा हि राज्यमिदं प्राप्य नृपस्याश्वपतेः सुता दुःखितानां सपत्नीनां न करिष्यति शोभनं न भरिष्यति कौसल्यां सुमित्रां च सुदुःखितां भरतो राज्यमासाद्य कैकेय्यां पर्यवस्थितः तामार्यां स्वयमेवेह राजानुग्रहणेन वा सौमित्रे भरकौसल्यामुक्तमर्थममुं चर एवं मयि च ते भक्तिर्भविष्यति सुदर्शिता धर्मज्ञगुरुपूजायां धर्मश्चाप्यतुलो महान् एवं कुरुष्व सौमित्रे मत्कृते रघुनन्दन अस्माभिर्विप्रहीणाया मातुर्नो न भवेत् सुखम् एवमुक्तस्तु रामेण लक्ष्मणश्लक्ष्णया गिरा प्रत्युवाच तदा रामं वाक्यज्ञो वाक्यकोविदं तवैव तेजसा वीरभरतः पूजयिष्यति कौसल्यां च सुमित्रां च प्रयतो नास्ति संशयः यदि दुःस्थो न रक्षेत भरतो राज्यमुत्तमम् प्राप्य दुर्मनसा वीरगर्वेण च विशेषतः तमहं दुर्मतिं क्रूरं वधिष्यामि न संशयः तत्पक्षानपि तान् सर्वांस् त्रैलोक्यमपि किं तु सा कौसल्याभिभृया दार्या सहस्रं मद्विधानपि यस्या सहस्रं ग्रामाणां सम्प्राप्तमुपजीविनां तदात्मभरणे चैव मम मातुस्तथैव च पर्याप्ता मद्विधानां च भरणाय मनस्विनि कुरुष्व मामनुचरं वैधर्म्यं नेह विद्यते कृतार्थोऽहं भविष्यामि तव चार्थः प्रकल्प्यते धनुरादाय सगुणं खनित्रपिटकाधरः अग्रतस्ते गमिष्यामि पन्थानं तव दर्शयन् आहरिष्यामि ते नित्यं मूलानि च फलानि च वन्यानि च तथान्यानि स्वाहार्हाणि तपस्विनां भवांस्तु सह वैदेह्या गिरिसानुशुरंस्यसे अहं सर्वं करिष्यामि जाग्रतस्वपतश्च ते रामस्त्वनेन वाक्येन सुप्रीतः प्रत्युवाचतम्
वृजा पृच्छस्व सौमित्रे सर्वमेव सुहृज्जनम् ये च राज्ञो ददौ दिव्ये महात्मा वरुणस्वयं जनकस्य महायज्ञे धनुषि रौद्रदर्शने अभेद्ये कवचे दिव्ये तूणी चाक्षय्यसायकौ आदित्य विमलाभौ द्वौ खड्गौ हेम परिष्कृतौ सत्कृत्य निहितं सर्वमेतदाचार्य सद्मनि सर्वमायुधमादाय क्षिप्रमाव्रज लक्ष्मण ससुहृज्जनमामन्त्र्य वनवासाय निश्चितः इक्ष्वाकुगुरुमागम्य जग्राहायुधमुत्तमं तद्दिव्यं राजशार्दूलः सत्कृतं माल्यभूषितं रामाय दर्शयामास सौमित्रिः सर्वमायुधं तमुवाचात्मवान् रामः प्रीत्या लक्ष्मणमागतं काले त्वमागतः सौम्य काङ्क्षिते मम लक्ष्मणम् अहं प्रदातुमिच्छामि यदिदं मामकं धनं ब्राह्मणेभ्यस्तपस्विभ्यस्त्वया सह परन्तपं वसन्तीह दृढं भक्त्या गुरुषु द्विजसत्तमाः तेषामपि च मे भूयः सर्वेषां चोपजीविनां वसिष्ठपुत्रं तु सुयज्ञमार्यं त्वमानयाशु प्रवरं द्विजानाम् अपि प्रयास्यामि वनं समस्तानभ्यर्च्य शिष्टानपरान् द्विजातीन् इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायाम् अयोध्याकाण्डे एकत्रिंशत् सर्गः अथ द्वात्रिंशत् सर्गः ततशासनमाज्ञाय भ्रातुः प्रियकरं हितं गत्वा स प्रविवेवाशु सुयज्ञस्य निवेशनम् तं विप्रमग्न्यगारस्थं वन्दित्वा लक्ष्मणो ब्रवीत् सखेभ्या गच्छ पश्य त्वं वेश्म दुष्करकारिणः ततः सन्ध्यामुपास्थाय गत्वा सौमित्रिणा सह ऋद्धं स प्राविशल्लक्ष्म्या रम्यं रामनिवेशनम् तमागतं वेदविदं प्राञ्जलिः सीतया सह सुयज्ञमभिचक्राम राघवोऽग्निमिवार्चितं जातरूपमयैर्मुख्यैरङ्गदैः कुण्डलैः शुभैः सहेमसूत्रैर्मणिभिः केयूरैर्वलयैरपि अन्यैश्च रत्नैर्बहुभिः काकुत्स्थः प्रत्यपूजयत् सुयज्ञं स तदोवाच रामः सीता प्रचोदितः हारं च हेमसूत्रं च भार्यायै सौम्यहारय रशनां चाथ सा सीता दातुमिच्छति ते सखि अङ्गदानि च चित्राणि केयूराणि शुभानि च प्रयच्छति सखी तुभ्यं भार्यायै गच्छति वनं पर्यङ्कमग्र्यास्तरणं नानारत्नविभूषितं तमपीच्छति वै देही प्रतिष्ठापयितुं त्वयि नागशत्रुञ्जयो नाम मातुलोऽयं ददौ मम तं ते निष्कसहस्रेण ददामि द्विजपुङ्गव इत्युक्तः स तु रामेण सुयज्ञः प्रतिगृह्य तत् रामलक्ष्मणसीतानां प्रयुयोजाशिषः शिवाः अथ भ्रातरमव्यग्रं प्रियं रामः प्रियं वदं सौमित्रिं तमुवाचेदं ब्रह्मेव त्रिदशेश्वरम् अगस्त्यं कौशिकं चैव ताभुभौ ब्राह्मणोत्तमौ अर्चयाहूय सौमित्रे रत्नैः सस्यमिवाम्बुभिः तर्पयस्व महाबाहो गोसहस्रेण राघव सुवर्णरजतैश्चैव मणिभिश्च महाधनैः कौसल्यां च याशीर्भिर्भक्तः पर्युपतिष्ठति आचार्यस्तैत्तिरीयाणामभिरूपश्च वेदवित्
तस्य यानं च दासीश्च सौमित्रे संप्रदापय कौशेयानि च वस्त्राणि यावत् तुष्यति सद्विजः सूतश्चित्ररथश्चार्यः सचिवः सुचिरोषितः तोषयैनं महार्हैश्च रत्नैर्वस्त्रैर्धनैस्तथा पशुकाभिश्च सर्वाभिर्गवां दशशतेन च ये चेमे कठकालापा बहवो दण्डमाणवाः नित्यस्वाध्यायशीलत्वान्नान्यत् कुर्वन्ति किञ्चन अलसा स्वादुकामाश्च महतां चापि सम्मताः तेषामशीतियानानि रत्नपूर्णानि दापय शालिवाः सहस्रं च द्वेषते भद्रकांस्तथा व्यञ्जनार्थं च सौमित्रे गोसहस्रमुपाकुरु मेखलीनां महासङ्घः कौसल्यां समुपस्थितः तेषां सहस्रं सौमित्रे प्रत्येकं सम्प्रदापय अम्बा यथा नो नन्देच्च कौसल्या मम दक्षिणां तथा द्विजातीं स्तान् सर्वान् लक्ष्मणार्चय सर्वशः ततः पुरुषशार्दूलस्तद्धनं लक्ष्मणस्वयं यथोक्तं ब्राह्मणेन्द्राणामददाद्धनदो यथा अथा ब्रवीद् बाष्पगलांस्तिष्ठतश्चोपजीविनः सप्रदाय बहुद्रव्यमेकैकस्योपजीवनम् लक्ष्मणस्य च यद्वेश्म गृहं च यदिदं मम अशून्यं कार्यमेकैकं यावदागमनं मम इत्युक्त्वा दुःखितं सर्वं जनं तमुपजीविनम् उवाचेदं धनाध्यक्षं धनमानीयतां मम ततोऽस्य धनमाजहृः सर्व एवोपजीविनः सराशिः सुमहांस्तत्र दर्शनीयो ह्यदृश्यत ततः स पुरुषव्याघ्रस्तद्धनं सह लक्ष्मणः द्विजेभ्यो बालवृद्धेभ्यः कृपणेभ्यो ह्यदापयत् तत्रासीत् पिङ्गलो गार्ग्यस्त्रिजटो नाम वै द्विजः क्षतवृत्तिर्वने नित्यं फालकुद्दाललाङ्गलीं तं वृद्धं तरुणी भार्या बालानादाय दारकान् अब्रवीद् ब्राह्मणं वाक्यं स्त्रीणां भर्ता हि देवता अपास्य फालं कुद्दालं कुरुष्व वचनं मम रामं दर्शय धर्मज्ञं यदि किञ्चिदवाप्स्यसि सभार्याया वच श्रुत्वा शाटीमाच्छाद्य दुच्छदाम् सप्रादिष्ठत पन्थानं यत्र रामनिवेशनं भृग्वङ्गिरः समं दीप्त्या त्रिजटं जनसंसदि आपञ्चमाया कक्ष्याया नैतं कश्चिदवारयत् स राममासाद्य तदा त्रिजटो वाक्यमब्रवीत् निर्धनो बहुपुत्रोऽस्मि राजपुत्रमहाबल क्षतवृत्तिर्वने नित्यं प्रत्यवेक्षस्व मामिति तमुवाच ततो रामः परिहाससमन्वितं गवां सहस्रमप्येकं न च विश्राणितं मया परिक्षिपसि दण्डेन यावत्तावदवाप्स्यते सशाटीं परितः कट्यां सम्भ्रान्तः परिवेष्ट्यताम् आविध्यदण्डं चिक्षेप सर्वप्राणेन वेगतः सतीर्त्वा सरयूपारं दण्डस्तस्य कराच्युतः गोव्रजे बहुसाहस्रे पपातोक्षणसन्निधौ तं परिष्वज्य धर्मात्मा तस्मात् सरयूतटात् आनयामास तागावस्त्रिजटस्याश्रमं प्रति उवाच च तदा रामस्तं गार्ग्यमभिसान्त्वयन् मन्युर्न खलु कर्तव्यः परिहासो ह्ययं मम इदं हि तेजस्तव यद्दुरत्ययं तदेव जिज्ञासितुमिच्छतामयम् इमं भवानर्थमभिप्रचोदितो वृणीष्व किं चेदपरं व्यवस्यसि ब्रवीमि सत्येन न ते स्म यन्त्रणां धनं हि यद्यन्मम विप्रकारणात्
भवत्सु सम्यक् प्रतिपादनेन मयार्जितं चैव यशस्करं भवेत्। ततः स भार्यस्त्रिजटो महामुनिर्गवामनीकं प्रतिगृह्य मोदितः। यशोबलप्रीतिसुखोपबृंहणीस्तदाशिषः प्रत्यवदन्महात्मनः। स चापि रामः प्रतिपूर्णपौरुषो महाधनं धर्मबलैरुपार्जितम्। नियोजयामास सुहृज्जने चिराद्यथार्ह सम्मानवचः प्रचोदितः। द्विजः सुहृद्भृत्यजनोऽथवा तदा दरिद्रभिक्षाचरणश्च यो भवेत्। न तत्र कश्चिन्न बभूवतर्पितो यथार्ह सम्माननदानसम्भ्रमैः। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायाम् अयोध्याकाण्डे द्वात्रिंशः सर्गः। अथ त्रयस्त्रिंशः सर्गः। दत्त्वा तु सह वैदेह्या ब्राह्मणेभ्यो धनं बहु जग्मतुः पितरं द्रष्टुं सीतया सह राघवौ। ततो गृहीते प्रेष्याभ्यामशोभेतां तदायुधे मालादामभिरासक्ते सीतया समलङ्कृते। ततः प्रासादहर्म्याणि विमानशिखराणि च अभिरुह्य जनश्रीमानुदासीनोऽव्यलोकयत्। न हि रथ्याः सुशक्यन्ते गन्तुं बहुजनाकुलाः। आरुह्य तस्मात् प्रासादात् दीनाः पश्यन्ति राघवम्। पदातिं सानुजं दृष्ट्वा ससीतं च जनास्तदा ऊचुर्बहुजनावाच शोकोपहत चेतसः। यम्यान्तमनुयाति स्म चतुरङ्गबलं महत् तमेकं सीतया सार्धमनुयाति स्म लक्ष्मणः। ऐश्वर्यस्य रसज्ञः सन् कामानां चाकरो महान्। नेच्छत्येवानृतं कर्तुं वचनं धर्मगौरवात्। या न शक्या पुरा द्रष्टुं भूतैराकाशगैरपि तामद्य सीतां पश्यन्ति राजमार्गगता जनाः। अङ्गरागोचितां सीतां रक्तचन्दनसेविनीं वर्षमुष्णं च शीतं शनेष्यत्याशु विवर्णताम्। अद्य नूनं दशरथः सत्त्वमाविश्य भाषते न हि राजा प्रियं पुत्रं विवासयितुमर्हति। निर्गुणस्यापि पुत्रस्य कथं स्याद्विनिवासनं किं पुनर्यस्य लोकोऽयं जितो वृत्तेन केवलम्। आनृशंस्यमनुक्रोशश्रुतं शीलं दमश्रमः। राघवं शोभयन्त्येते षड्गुणाः पुरुषर्षभं तस्मात् तस्योपघातेन प्रजाः परमपीडिताः। औदकानीव सत्त्वानि ग्रीष्मे सलिलसंक्षयात्। पीडया पीडितं सर्वं जगदस्य जगत्पतेः। मूलस्येवोपघातेन वृक्षः पुष्पफलोपगः। मूलं ह्येष मनुष्याणां धर्मसारो महाद्युतिः। पुष्पं फलं च पत्रं च शाखाश्चास्येतरे जनाः। ते लक्ष्मणैव क्षिप्रं सपत्न्यः सह बान्धवाः। गच्छन्तमनुगच्छामो येन गच्छति राघवः। उद्यानानि परित्यज्य क्षेत्राणि च गृहाणि च एकदुःखसुखाराममनुगच्छाम धार्मिकम्। समुद्धृतनिधानानि परिध्वस्ताजिराणि च उपात्तधनधान्यानि हृतसाराणि सर्वशः। रजसाभ्यवकीर्णानि परित्यक्तानि दैवतैः। मूषकैः परिधावद्भिरुद्बिलैरावृतानि च। अपेतोदकधूमानि हीनसम्मार्जनानि च। प्रनष्टबलिकर्मेज्या मन्त्रहोमजपानि च। दुष्कालेनेव भग्नानि भिन्नभाजनवन्ति च।
अस्मत्यक्तानि कैकेयी वेश्मानि प्रतिपद्यतां वनं नगरमेवास्तु येन गच्छति राघवः अस्माभिश्च परित्यक्तं पुरं सम्पद्यतां वनं बिलानि दंष्ट्रिणः सर्वे सानूनि मृगपक्षिणः त्यजन्तु अस्मद्भयाद्भीता गजाः सिंहावनान्यपि अस्मत्यक्तं प्रपद्यन्तु सेव्यमानं त्यजन्तु च तृणमांसफलादानां देशं व्यालमृगद्विजं प्रपद्यतां हि कैकेयी सपुत्रा सह बान्धवैः राघवेण वयं सर्वे वने वत्स्याम निर्वृताः इत्येवं विविधा वाचो नाना जनसमीरिताः शुश्राव राघव श्रुत्वा नविचक्रेस्य मानसं स तु वेश्म पुनर्मातुः कैलासशिखरप्रभम् अभिचक्रामधर्मात्मा मत्तमातङ्गविक्रमः विनीतवीरपुरुषं ब्रविष्यतु नृपालयं ददर्शावस्थितं दीनं सुमन्त्रमविदूरतः प्रतीक्षमाणोऽभिजनं तदार्तमनार्तरूपः प्रहसन्निवाच जगाम रामः पितरं दिदृक्षुः पितुर्निदेशं विधिवच्चिकीर्षुः तत्पूर्वमैक्ष्वाकसुतो महात्मा रामो गमिष्यन् नृपमार्तरूपं व्यतिष्ठत प्रेक्ष्य तदा सुमन्त्रं पितुर्महात्मा प्रतिहारणार्थं पितुर्निदेशेन तु धर्मवत्सलो वनप्रवेशे कृतबुद्धिनिश्चयः स राघवः प्रेक्ष्य सुमन्त्रमब्रवीन्निवेदय स्वागमनं नृपाय मे इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायाम् अयोध्याकाण्डे त्रयस्त्रिंशत् सर्गाः अथ चतुस्त्रिंशत् सर्गाः ततः कमलपत्राक्षश्यामो निरुपमो महान् उवाच रामस्तं सूतं पितुराख्याहि मामिति स राम प्रेषितः क्षिप्रं सन्तापकलुषेन्द्रियं प्रविश्य नृपतिं सूतो निःश्वसन्तं ददर्शः उपरक्तमिवादित्यं भस्मच्छन्नमिवानलम् तटाकमिव निस्तोयमपश्यज्जगतीपतिम् आबोध्य च महाप्राज्ञः परमाकुलचेतनम् राममेवानुशोचन्तं सूतः प्राञ्जलिरब्रवीत् तं वर्धयित्वा राजानं पूर्वं सूतो जयाशिषां भयविक्लवया वाचा मन्दया श्लक्ष्णया ब्रवीत् अयं स पुरुषव्याघ्रो द्वारि तिष्ठति ते सुतः ब्राह्मणेभ्यो धनं दत्त्वा सर्वं चैवोपजीविनां सत्त्वां पश्यतु भद्रं ते रामः सत्यपराक्रमः सर्वान् सुहृदापृच्छ्य त्वां हीदानीं दिदृक्षते गमिष्यति महारण्यं तं पश्य जगदीपते वृतं राजगुणैः सर्वैरादित्यमिव रश्मिभिः ससत्यवाक्यो धर्मात्मा गाम्भीर्यात् सागरोपमः आकाश इव निष्पङ्को नरेन्द्रः प्रत्युवाचतं सुमन्त्रानय मेदारान्ये केचिदिह मामकाः दारैः परिवृतः सर्वैर्द्रष्टुमिच्छामि राघवम् स्वान्तः पुरमतीत्यैव स्त्रियस्तावाक्यमब्रवीत् आर्यो ह्वयति वो राजा गम्यतां तत्र माचिरम् एवमुक्ता स्त्रियः सर्वा सुमन्त्रेण नृपाज्ञया प्रचक्रमुस्तद्भवनं भर्तुराज्ञाय शासनम् अर्धसप्तशतास्तत्र प्रमदास्ताम्रलोचनाः कौसल्यां परिवार
कार्याथ शनैर्जग्मुर्धृतव्रताः आगतेषु च दारेषु समवेक्ष्य महीपतिः उवाच राजा तं सूतं सुमन्त्रानय मे सूतं सा सूतो राममादाय लक्ष्मणं मैथिलीं तथा जगामाभिमुखस्तूर्णं सकाशं जगतीपतेः स राजा पुत्रमायान्तं दृष्ट्वा चारात्कृताञ्जलिम् उत्पपातासनात्तूर्णमार्तस्त्रीजनसंवृतः सोऽभिदुद्रावेगेन रामं दृष्ट्वा विशाम्पतिः तमसंप्राप्य दुःखार्तः पपातभुवि मूर्च्छितः तं रामोऽभ्यपतत्क्षिप्रं लक्ष्मणश्च महारथः विसंज्ञमिव दुःखेन सशोकं नृपतिं तथा स्त्रीसहस्रनिनादश्च सञ्जज्ञे राजवेश्मनि हा हा रामेति सहसा भूषणध्वनिमिश्रितः तं परिष्वज्य बाहुभ्यां ताबुभौ रामलक्ष्मणौ पर्यङ्के सीतया सार्धं रुदन्तः समवेशयन् अथ रामो मुहूर्तस्य लब्धसंज्ञं महीपतिम् उवाच प्राञ्जलिर्बाष्पशोकार्णवपरिप्लुतम् आपृच्छे त्वां महाराज सर्वेषामीश्वरोऽस्ति नः प्रस्थितं दण्डकारण्यं पश्य त्वं कुशलेन मां लक्ष्मणं चानुजानीहि सीता चान्वेतु मां वनं कारणैर्बहुभिस्तथ्यैर्वार्यमाणौ न चेच्छतः अनुजानीहि सर्वान्न शोकमुत्सृज्यमानद लक्ष्मणं मां च सीतां च प्रजापतिरिवात्मजान् प्रतीक्ष्यमाणमव्यग्रमनुज्ञां जगतीपतेः उवाच राजा सम्प्रेक्ष्य वनवासाय राघवम् अहं राघव कैकेय्या वरदानेन मोहितः अयोध्यायां त्वमेवाद्य भव राजा निगृह्य माम् एवमुक्तो नृपतिना रामो धर्मभृतां वरः प्रत्युवाचाञ्जलिं कृत्वा पितरं वाक्यकोविदः भवान् वर्षसहस्राय पृथिव्या नृपते पतिः अहं त्वरण्ये वत्स्यामि न मे राज्यस्य काङ्क्षिता नव पञ्च च वर्षाणि वनवासे विहृत्यते पुनः पादौ ग्रहीष्यामि प्रतिज्ञान्ते नराधिप रुदन्नार्तः प्रियं पुत्रं सत्यपाशेन संयुतः कैकेय्या चोद्यमानस्तु मिथो राजा तमब्रवीत् श्रेयसे वृद्धये तात पुनरागमनाय च गच्छ स्वारिष्टमव्यग्रः पन्थानमकुतो भयम् न हि सत्यात्मनस्तात धर्माभिमनसस्तव सन्निवर्तयितुं बुद्धिः शक्यते रघुनन्दनम् अद्य त्विदानीं रजनीं पुत्रमागच्छ सर्वथा एकाहं दर्शनेनापि साधु तावच्च राम्यहं मातरं मां च सम्पश्यन् वसे मामाद्य शर्वरीं तर्पितः सर्वकामैस्त्वं श्वः काल्ये साधयिष्यसि दुष्करं क्रियते पुत्र सर्वथा राघवप्रियम् त्वया हि मत्प्रियार्थं तु वनमेवमुपाश्रितं न चैतन्मे प्रियं पुत्र शपे सत्येन राघवं छन्नया चलितस्त्वस्मि स्त्रिया भस्माग्निकल्पया वञ्चनाया तु लब्धा मे तां त्वं निस्तर्तुमिच्छसि अनया वृत्तसादिन्या कैकेय्याभिप्रचोदितः न चैतदाश्चर्यतमं यत्त्वं ज्येष्ठः सुतो मम अपानृतकथं पुत्रपितरं कर्तुमिच्छसि अथ रामस्तदा श्रुत्वा पितुरार्तस्य भाषितं लक्ष्मणेन सह भ्रात्रा दीनो वचनमब्रवीत् प्राप्स्यामि यानद्य गुणान् को मे श्वस्तान् प्रदास्यति अपक्रमणमेवातः सर्वकामैरहं वृणे इयं स राष्ट्रा स जनाधनधान्य
समाकुलाम् माया विसृष्टा वसुधा भरताय प्रदीयताम् वनवासकृता बुद्धिर्न च मेद्य चलिष्यति यस्तु युद्धे वरो दत्तः कैकेय्यै वरदत्वयाम् दीयताम् निखिलेनैव सत्यस्त्वम् भव पार्थिव अहम् निदेशम् भवतो यथोक्तमनुपालयन् चतुर्दश समावत्स्ये वने वनचरैः सह मा विमर्शो वसुमती भरताय प्रदीयताम् न हि मे काङ्क्षितम् राज्यम् सुखमात्मनि वा प्रियम् यथा निदेशम् कर्तुम् वै तवैव रघुनन्दन अपगच्छतु ते दुःखम् मा भूर्बाष्पपरिप्लुतः न हि क्षुभ्यति दुर्धर्षः समुद्रः सरिताम् पतिः नैवाहम् राज्यमिच्छामि न सुखम् न च मेदिनी नैव सर्वाणि मान् कामान् न स्वर्गम् न च जीवितुम् त्वामहम् सत्यमिच्छामि नानृतम् पुरुषर्षभ प्रत्यक्षम् तव सत्येन सुकृतेन च ते शपे न च शक्यम् मया तातस्थातुम् क्षणमपि प्रभो सशोकम् धारय स्वेमम् न हि मेऽस्ति विपर्ययः अर्थितो ह्यस्मि कैकेय्या वनम् गच्छेति राघव मया चोक्तम् व्रजामीति तत्सत्यमनुपालये मा चोत्कण्ठाम् कृथा देव वने रंस्यामहे वयम् प्रशान्तहरिणा कीर्णे नानाशकुनिनादिते पिता हि दैवतम् तात देवतानामपि स्मृतम् तस्माद्दैवतमित्येव करिष्यामि पितुर्वचः चतुर्दश सुवर्षेषु गतेषु नृपसत्तमम् पुनर्द्रक्ष्यसि माम् प्राप्तम् सन्तापोऽयम् विमुच्यताम् येन संस्तम्भनीयोऽयम् सर्वो बाष्पकलो जनः सत्त्वम् पुरुषशार्दूल किमर्थम् विक्रियाम् गतः पुरम् च राष्ट्रम् च मही च केवला मया विसृष्टा भरताय दीयताम् अहम् निदेशम् भवतोऽनुपालयन् वनम् गमिष्यामि चिराय सेवितुम् मया विसृष्टाम् भरतो महीमिमाम् सशैलखण्डाम् सपुरोपकाननाम् शिवासु सीमास्वनुषास्तु केवलम् त्वया यदुक्तम् नृपते तथास्तु तत् न मे तथा पार्थिव धीयते मनो महत्सु कामेषु न चात्मनः प्रिये यथा निदेशे तव शिष्टसम्मते व्यपयितु दुःखम् तव मत्कृते नघ तदद्य तैवानघ राज्यमव्ययम् न सर्वकामान् वसुधाम् न मैथिलीम् न चिन्तितम् त्वामनृतेन योजयन् वृणीय सत्यम् व्रतमस्तु ते तथा फलानि मूलानि च भक्षयन्वने गिरींश्च पश्यन् सरितः सरांसि च वनम् प्रविश्यैव विचित्रपादपम् सुखी भविष्यामि तवास्तु निर्वृतिः एवम् स राजा व्यसनाभिपन्नस्तापेन दुःखेन च पीड्यमानः आलिङ्ग्य पुत्रम् सुविनिष्टसंज्ञो भूमिम् गतो नैव चिचेष्ट किञ्चित् देव्यः समस्तारुरुदुः समेतास्ताम् वर्जयित्वा नरदेव पत्नीम् रुदन् सुमन्त्रोऽपि जगाममूर्च्छाम् हा हा कृतम् तत्र बभूव सर्वम् इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये चतुर्विंशतिसहस्रिकायाम् संहितायाम् अयोध्याकाण्डे चतुस्त्रिंशत् सर्गाः अथ पञ्चत्रिंशत् सर्गाः ततो निधूय सहसा शिरो निश्वस्य चासकृत् पाणिम् पाणौ विनिष्पिष्य दन्तान् कटकटाय्य च लोचने कोपसंरक्ते वर्णम् पूर्वोचितम् जहत् कोपाभिभूतः सहसा सन्तापमशुभम् गतः मनः समीक्ष्यमाणश्च सूतो दशरथस्य च कम्पयन्निव कैकेय्या हृदयम् वाक्षरैषितैः
वाक्यवज्रैरनुपमैर्निर्भिन्दन्निव चाशुभैः कैकेय्याः सर्वमर्माणि सुमन्त्रः प्रत्यभाषत यस्यास्तव परित्यक्तो राजा दशरथ स्वयं भर्ता सर्वस्य जगतः स्थावरस्य चरस्य च नह्यकार्यतमं किञ्चित् तव देवीह विद्यते पतिघ्नीं त्वामहं मन्ये कुलघ्नीमपि चान्ततः यन्महेन्द्रमिवाजय्यं दुष्प्रकम्प्यमिवाचलं महोदधिमिवाक्षोभ्यं सन्तापयसि कर्मभिः मावमंस्था दशरथं भर्तारं वरदं पतिं भर्तुरिच्छा हि नारीणां पुत्रकोट्या विशिष्यते यथा वयो हि राज्यानि प्राप्नुवन्ति नृपक्षये इक्ष्वाकुकुलनाथेऽस्मिं स्तं लोपयितुमिच्छसि राजा भवतु ते पुत्रो भरतः शास्तु मेदिनी वयं तत्र गमिष्यामो यत्र रामो गमिष्यति न च ते विषये कश्चित् ब्राह्मणो वस्तुमर्हति तादृशं त्वममर्यादमद्य कर्म करिष्यसि नूनं सर्वे गमिष्यामो मार्गं रामनिषेवितं त्यक्ताया बान्धवैः सर्वैर्ब्राह्मणैः साधुभिः सदा का प्रीतिराज्यलाभेन तव देवि भविष्यति तादृशं त्वममर्यादं कर्म कर्तुं जिगीर्षसि आश्चर्यमिव पश्यामि यस्यास्ते वृत्तमीदृशम् आचरन्त्यानविदृता सद्यो भवति मेदिनी महाब्रह्मर्षि सृष्टा वा ज्वलन्तो भीमदर्शनाः दिग्वाग्दण्डान हिंसन्ति रामप्रव्राजने स्थितां आम्रं छित्त्वा कुठारेण निम्बं परिचरेत्तु कः यश्चैनं पयसा सिञ्चन्नैवास्य मधुरो भवेत् आभिजात्यं हि ते मन्ये यथा मातुस्तथैव च न हि निम्बात् श्रवेत् क्षौद्रं लोके निगदितं वचः तव मातुरसद्ग्राहं विद्म पूर्वं यथा श्रुतं पितुस्ते वरदः कश्चिद्ददौ वरमनुत्तमं सर्वभूतरुतं तस्मात् सञ्जज्ञे वसुधाधिपः तेन तिर्यग्गतानां च भूतानां विदितं वचः ततो जृम्भस्य शयने विरुताद्भूरिवर्चसः पितुस्ते विदितो भावः स तत्र बहुधा हसत् तत्र ते जननी क्रुद्धा मृत्युपाशमभीप्सति हासं ते नृपते सौम्य जिज्ञासामीति चाब्रवीत् नृपश्चोवाच तां देवीं हासं शंसामि ते यदि ततो मे मरणं सद्यो भविष्यति न संशयः माता ते पितरं देवि पुनः केकयमब्रवीत् शंस मे जीव वा मा वा न मां त्वं प्रहसिष्यसि प्रियया च तथोक्तः स केकयः पृथिवीपतिः तस्मै तं वरदायार्थं कथयामास तत्त्वतः ततः स वरदः साधु राजानं प्रत्यभाषत म्रियतां ध्वंसतां वेयं मा शंसीस्त्वं महीपते स तच्छ्रुत्वा वचस्तस्य प्रसन्नमनसो नृप मातरं ते निरस्याशु विजहार कुबेरवत् तथा त्वमपि राजानं दुर्जनाचरिते पथि असद्ग्राहमिमं मोहात् पुरुषे पापदर्शिनि सत्यश्चात्र प्रवादोऽयं लौकिकः प्रतिभाति मां पितॄन् समनुजायन्ते नरा मातरमङ्गनाः नैवं भव गृहाणेदं यदाह वसुधाधिपः भर्तुरिच्छामुपास्वेह जनस्यास्य गतिर्भव मा त्वं प्रोत्साहिता पापैर्देवराजसमप्रभं भर्तारं लोकभर्तारमसद्धर्ममुपादध न हि मिथ्या प्रतिज्ञातं करिष्यति तवानघः श्रीमान् दशरथो राजा देवि राजीवलोचनः ज्येष्ठो वदान्यः कर्मण्यः स्वधर्मस्यापि रक्षिताम्
रक्षिता जीवलोकस्य बलिरामोऽभिषिच्यताम् परिवादो हि ते देवि महाल्लोके चरिष्यति यदि रामो वनं याति विहाय पितरं नृपं स्वराज्यं राघवः पातु भवत्वं विगतज्वरां न हि ते राघवादन्यः क्षमः पुरवरे वसन् रामे हि यौवराज्यस्थे राजा दशरथो वनं प्रवेक्ष्यति महेश्वासः पूर्ववृत्तमनुस्मरन् इति सान्त्वैश्च तीक्ष्णैश्च कैकेयीं राजसंसदि भूयः संक्षोभयामास सुमन्त्रस्तु कृताञ्जलिः नैव सा क्षुभ्यते देवी न च स्म परिदूयते न चास्या मुखवर्णस्य लक्ष्यते विक्रिया तदा इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायाम् अयोध्याकाण्डे पञ्चत्रिंशः सर्गाः।